तथा वा कलत्रं गुरोपादपद्मे मनश्चेन लग्नम्। ततः किं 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 ततः किं। षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति। षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति। गुरोपादपद्मे मनश्चेन लग्नम्। ततः किं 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 ततः किं। क्षमामण्डले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्दम्। गुरोपादपद्मे मनश्चेन लग्नम्। ततः किं ततः किं ततः किं ततः किं। यशो मे गतं दिक्षुदानप्रतापा जगद्वस्तु सर्वं करे यत् प्रसादात्। गुरोपादपद्मे मनश्चेन लग्नम्। ततः किं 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 ततः किं। अरण्येन वा स्वास्य गेहेन कार्ये अरण्येन वा स्वास्थ्यगेहेन कार्ये न देहे मनो वर्तते मे त्वनर्घे। गुरोपादपद्मं गुरोपादपद्मे मनश्चेन लग्नम्। ततः किं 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 ततः किं। शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचेत्रं धनं मेरुतोल्यं गुरोपादपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किं। शिवोऽहं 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 शिवोऽहं। शरीरं स्वरूपं तथा वा कलत्रं यशश्चारुचेत्रं धनं मेरुतोल्यं गुरोपादपद्मे मनश्चेन लग्नं ततः किं ततः किं ततः किं ततः किं। शिवोऽहं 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 शिवोऽहं। महादेवमेकं स्मरामि स्मरामि महादेवमेकं स्मरामि स्मरामि गतिस्त्वं गतिस्त्वं त्वमेका भवानी गतिस्त्वं गतिस्त्वं त्वमेका भवानी गतिस्त्वं गतिस्त्वं त्वमेका भवानी। महादेवमेकं स्मरामि स्मरामि गतिस्त्वं गतिस्त्वं त्वमेका भवानी गतिस्त्वं गतिस्त्वं त्वमेका भवानी गतिस्त्वं गतिस्त्वं त्वमेका भवानी। महादेवमेकं स्मरामि स्मरामि महादेवमेकं स्मरामि स्मरामि महादेवमेकं स्मरामि स्मरामि।